रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। आंध्र प्रदेश संस्कृत भारती माध्यमेन रामायण ओलिम्पियाड् इति कश्चन कार्यक्रमः आरब्धः। तस्य च मुख्यं लक्ष्यं संस्कृतमाध्यमेन रामायणं, रामायणमाध्यमेन संस्कृतम्। अत्र इदं प्रयोजनं भवति, संस्कृतं सर्वे आपाततः जानन्ति, तर्हि रामायण तत् संस्कृतेन रामायणं यदि पठेम तर्हि रामायणस्य ज्ञानं भवति। रामायणमपि इतरभाषासु ज्ञायते। अधुना विदितस्य ज्ञानस्य संस्कृतमाध्यमेन अध्ययनं कुर्मः चेत् तदा संस्कृतमपि प्रवृद्धं भवति इति लक्ष्यम् इदं भवति। सर्वेषां कृते इदम् ओलिम्पियाड् निःशुल्करूपेण दीयते, ततः सर्वे ज्ञानम् अर्जयन्ति उभयथापि। पुनः परीक्षा अपि चाल्यते। परीक्षाचालनाय परीक्षाशुल्कं भवति अत्यल्पं, केवलं 100 रूप्यकाणि। 100 रूप्यकाणि दत्वा तत्र लग्नाः भवन्ति चेत् परीक्षा चाल्यते। परीक्षायाम् अत्युत्तमान् अङ्कान् ये प्राप्नुवन्ति तेषां कृते 24,000 रूप्यकाणि पुरस्काररूपेण दीयन्ते। यतः रामायणं सम्पूर्णतया 24 श्लोकात्मकं भवति, एकैकस्य श्लोकस्य एकैकं रूप्यकम् इति 24,000 रूप्यकाणि दीयन्ते। कदाचित् तत्रापि ते न्यूनान् अङ्कान् प्राप्नुवन्ति, तेषां प्रोत्साहनार्थमपि अस्माभिः द्वितीयपुरस्कारत्वेन 18,000 रूप्यकाणि दीयन्ते। ततोपि किञ्चित् प्रोत्साहनं कर्तुं 12,000 रूप्यकाणि दीयन्ते। इदं च अस्माकं संस्कृतभारतीपक्षतः आन्ध्रप्रदेश संविधानात् तत् अस्माभिः दीयते। अस्य च प्रोत्साहनं कुर्वन्तु। त्वदन्तां सद्यः रामायणं पठन्तु, सद्यः संस्कृतम् अधिगच्छन्तु। उभयथापि उपयोगिनी भवति इयं प्रणाली। एकक्रिया व्यर्थकरी बभूव इति वत् सर्वत्र इदं रामायणं प्रचारं गच्छतु। संस्कृतं वर्धताम् अविवर्धताम्। यावस्थास्यन्ति गिरयः यावदत्र महीतले तावत् रामायणी कथा लोकेषु प्रचलिष्यति इति न्यायेन सम्पूर्णतया रामायणस्य प्रचारो भवतु, संस्कृतस्य अभिवृद्धिर्भवतु, सर्वे संस्कृतज्ञाः भवन्तु। जयत्यति बलो रामः। हरि ओम्।